दधातु ओम शांति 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 भद्रं कर्णे विष्णुर्याम देवाः भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टवागोंसस्तनोभिः विषेम देवहितैः यदायुस्वाहा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वाहा आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सौर्यश्च सञ्च स्करर्थिया स्वाहा वायुवश्वा रश्मिपदयः ीच्यात्मानो अद्रुहः देवीर्भुवनसोवरीः पुत्रमत्मायमे सुतः स्वाहा महानाम् निर्महामानाः महसो महसस्वः देवीः पर्जन्यसोवरीः पुत्रमत्मायमे सुतः स्वाहा अभाष्ण्योष्णिमपारक्षः अभाष्ण्योष्णिमपारघम् अभाघ्रामपचावर्त्यम् अपदेवीरितो हितः स्वाहा वज्रं देवीरजिताकुश्च देवसूवरी आदित्यानदिदिं देवी योनिनोर्ध्वमुदीशतः स्वाहा शिव नश्यन्तमा भवन्तु आप ओषधयः सुमृडीका सरस्वती मा देव्योमसन्दृशि स्वाहा स्मृतिः प्रत्यक्षमयि दिह्यमो हनुमानश्च दुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधा आस्यते स्वाहा सूर्यो मरीचिमा दत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण कालविशेषणम् स्वाहा नदीव प्रभवात् काचित् स्यन्दते यथा तान् नद्योऽभिसमायन्ति सतेन निवर्तते स्वाहा एवं नाना समुत्थानाः संवत्सरग्श्रिता अनुषश्च वहषश्च समवयन्त्रितम् स्वाहा सदैः सर्वैः समाविष्टः सन्न निवर्तते अधिसंवत्सरं विद्यात् क्षणे स्वाहा अनुभिश्च वहद्भिश्च